श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीनवनीतहनुमत्शतकं श्रीवत्सवंशकलशोदधि कौस्तुभस्य श्रीवासराघवगुरोस्तनयं ततश्च विद्या अवाप्य विबुधोत्तमतां दधानं कुर्वे सदा ह्यधिगुरुं करुणाकराख्यं। नवनीतमयं नौमि नवसंवत्सरे कपिं नवमीजपदासक्तं नवव्याकृतिपण्डितं निषङ्गी नवनीतेन निषङ्गी स्वजनेषु च निषङ्गी यजुषां लक्ष्ये निषङ्गी क्षेमदोऽस्तु मे। नवनीतविलिप्ताङ्गो नवनीतविलेपनं नवं चक्रे यदीयानां नवं मां तनुतादयम्। नटडखाजसूत्राणां स्फुटं वेता गिरा मुनेः घटजस्य ह्यदं केतुपटस्थः क्षेमदोऽस्तु मे। हनुमानवतां श्रेष्ठो हनुमानस्तु मे श्रियै मनुवंशहरेर्नाम्ना मनुमानिति विश्रुतः। अञ्जनाबतनौ रक्तम् अञ्जनातनयं भजे भञ्जनं विष्टतां दत्ते रञ्जनं स्वजनस्य यः। रामाङ्गवर्णनं कृत्वा श्यामां रामस्य सुन्दरीं भामा पूर्णमुखीं चक्रे यो मां पायात् स मारुतिः। बाहुवेगोतुलं लोके प्राहुर्यं स कपीश्वरः राहुमातुर्निर्हन्ता मां राहुकेतुभयादवेत्। मन्देतरदयायुक्तं मन्दसोदरमन्त्रिणं मन्दपीडानिवृत्त्यख्यं मन्दरेण समं भजे। आयुषात सुदीर्तेन वायुसूनमलङ्कृतं नायुतसेवा मानस्यादायुषा महता भुवि। हेमाचलसमाकारं रामाङ्किरतमाश्रये सामादिवेदसारज्ञं सीमातीतयशो निधिं। स पिता पवनो यस्य कपिवर्यश्च केसरी अपिवद्वचनं यस्य कपिसिंहस्य मामवेत्। स्कन्दतातांशमूर्तियो मन्दतातेन शिक्षितः कन्दुकीकृतकैलासनन्दनारिः स मामवेत्। वातात्मजातमीडेऽहं सीताशोकहरं कपिं पातालभवनाप्नो मां पातस्ते यस्य विक्रमः। करिराजगतौ मायानरिविष्णौ सदा रतः हरिनाशमसौ कृत्वा परिपातु कपिः स माम्। पलाशदण्डपाणिः सन् पलाशनिधनं ददात् फलाशाच्च सूर्यो व्यात् मालान्याश्वपह्यत्य मां। हरिपादरतो नित्यं हरिराजस्य मन्त्रिषु गरिमादिसुसिद्ध्याढ्यः हरिभक्तिं ददातु मे। हस्ते भेषजगोन्तेन्द्रं हस्तिवक्त्रपितुः प्रियं मस्तके च ददत्पायात् निस्तुलो मां कपीश्वरः। नादागमरसज्ञोऽयं पादाब्जे ध्यायतः सदा वेदाननस्य सर्वस्वं दाता मे नात्र संशयः। वर्णालयमातीर्णः करुणामिव रूपिणी तरुमूले समासेवे कुरुतात् करुणामयी। अच् प्रकरणम् अङ्गदादिनुतो दद्यात् मङ्गलं मारुतिर्मम रङ्गनाथरते तस्मिन् तुङ्गकीर्तिरते सदा। आनन्दं ब्रह्मणो विद्वांस आनन्दान् तनुतात् नतान् वीनं दमयतो वेगात् सानन्दो यस्य राघवः। इनमीडे हरीन्द्रैस्तं पनसादिभिरानतं वनवासरते सक्तं जनकस्य गिराहरौ। ईरयन्तं सदा रामतारकं तमहं भजे नीरदिं प्रसुमुत्तीर्णं कीरवाण्याः कृते कपिम्। उदये द्युमनिं स्वीये उदये ग्रसितुं प्लुतः हृदयं मेधिरूढः सन् सदयं सम्प्रसीदतु। ऊनकार्यरतात्तस्मात् हीनराक्षसपुङ्गवात् येन देव्युद्धत्ता चित्तं तेन मे नाथवत्सदा। रुक्षवृन्दवचो वृद्धः यक्षजाता रिपौ रतः रक्षसां नाशको भूयाद्रक्षणाय सदा मम। रुणाति निजगानेन गोना हरिसमाकृतिः वीणामुनेश्च जेतायं शोणायितहनुः कपिः।
एक एव समर्थो यो शोककाननभञ्जने साकमेष मया भूयात् पाकचिन्ता हरन्मम ऐन्द्रशत्रुकपेर्मित्रम् ऐन्द्रव्याकृतिवल्लभम् ऐन्द्रिकाकाक्षिहारीष्टं सान्द्रभक्तिरहं भजे ओगमेघस्वनो वाग्मी मेघनादरणे स्रजं मोगमाकलयद्वन्द्वं राघवे भक्तिमान् कपिः औषधदाद्रिधरो जैत्रघोषदो ध्वजमास्थितः तोषधः पाण्डवानीके भीष्यन् कुरुवाहिनीं अं सदा भावयन्तं तं अंसदेशे निजे स्थितं संसरतापहर्तारं तं शरण्युसुतं भजे इत्याभिधया ख्याते स इन्दे भक्तिमान् कपिः अयि मुखसूत्राणां य इहैको रहस्यवित् हल्प्रकरणं कनकाचलसङ्काशः मनसा धृतराघवः पनसा पूर्णकुच्चिर्मे धनमैन्द्रं ददातु सः खगराजसमो वीर्यं खगसम्पाति वाक्यतः सगरात्मजतामाप्तं गगनेन तरन्नवेत् गतिमान् मतिमानेषु पतिदूतः समागतः इति यो मानितो देव्या पतितं पालयेत् स मां घनमध्ये चरन् लङ्कावनमध्येत जानकीं घनदुःखादवन्पातु धनदानुजभीतितः इङ्ग्यादिशब्दं न जानेऽहं वेदि वह्निरिवज्ज्वलन् आदिमूलपदे सक्तस्वादिमूलर्च रक्ष मां चयं सर्वकलानां च जयं सर्वरणेष्वपि अयं चापि ददच्छेत् अयं मा कपिपुङ्गवः छायापतिविनेयोऽसौ मायानरिसदारतः मायाक्लेशहरो वाग्भिः पायाद स्मानपायतः जयं राघवसेनायां नयं वाचि निरन्तरं श्रियं चापि सदा भक्तेष्वयं दत्ते महाकपिः जशकूर्मादिरूपेषु तुषबुद्धिं ददत्स्वयं सुषमां राघवस्यैष इषमातनुते मतेः नादिरस्ति पदं नैव मेदिनीतनयाकृते सूदिताशोकधावत्वं वादिभीकरः रक्ष मां टङ्कहस्तकृतं पुण्यं टङ्कयत् हरता सदा कङ्कराजप्रिये नाहम् अङ्कितस्वह्यदं भजे तान्तं पादिं स्वयं छायाकान्तं न त्वाप्तवान् कपिः शान्तं रामं सदा ध्यायन् स्वान्तं भूषयतान् मम डमरोदितं सूत्रं कमलस्याप्तो भजन् अमलस्वान्तगम्भीरः मम शं तनुतां कपिः डालिवर्गं जयन् शुद्धे मालिनं जम्बुपूर्वकं वालिसोदरमन्त्री मां केलि मानवतात् कपिः नान्तकाव्यमहाहारे बान्तमेनं महाकपिं शान्तमेवं भजच्चित्तं नान्तमेति मुदो मम तमसीतारवासीयं कमला दुःखहारिणं तमसो दूरकं भक्ति नमसाहं वृणोमि तम् तं तमोषधूपर्णं यः तं हरन् सुह्यदामदात् तं ददत् भजतामेष तं परं भाति वानरः दयानिधिमहं मान्यं नया नमाश्रयं श्रये मयात्मजापतौ येन भयावतरणं कृतं धनदानुजसैन्यं यो गणघोषेण भीषयन् वनमस्य बभञ्जसौ गणकान्तिरतो जयेत् नगराजसुतातिथ्यं खगराजजवस्वयं न गतो कार्यशक्तो सावगदोऽस्तु सदा मम पलाशसैन्यहन्तासौ कलासु कुशलः कपिः नलादिसुह्यदामिष्टो मलानि नुदतात् मम फलायते रविर्यस्य फलायन्ते निशाचराः बलादस्य परं भीताः कलादक्षो विभाति सः बलारिसुतहन्तुर्यो बलादानपटुः कपिः स लाभाय भवेदस्मै शिलायुधधरप्रभुः भजतां क्षेमदो भक्त्या गजवक्त्रपितुः कपिः निजवीर्योदितो नित्यं गजसम्पत्प्रदोऽस्तु मे मनसोऽपि द्रुतं गच्छन् पनसादिभिरीडितः गणवर्णे रतो रामे मनसि स्तात् सदा मम यच्चकन्या हता येन रक्षसां जातिमाश्रिता पक्षमस्य जयं नेता रक्षतान् मारुतिः स माम् रजनीशमुखं रामं गजतुल्यगतिं च यः स जयं कुरुते नित्यं भजत्वं वायुनन्दनं लवतातरतं नौमि लवणाब्धिं पुरा
तरन् अवनं योतनोत्तस्य अवनी दुहितुः कपिः वनजायतनेत्रं तं मनसा चिन्तयन् सदा कनकाचलसङ्काशो जनयेन्मम सद्गतिं शतयोजनविस्तीर्णं प्लुतमन्दिमहं ततः कृतराघवकैङ्कर्यं स्तुतमीडेऽपि सीतया षडङ्गानापयो वेदान् फडं मत्वा पृथात् पुरा अडन्दिरहितं सोऽयं जडं मा पालयेत् कपिः सवनादावशक्तोऽहं पवनात्मज ते कृपाम् अवनायाश्रये दासः नवव्याकृतिपण्डितः हलपद्दित्यनां नाड्यां कलरावणपीडितम् अलमेकः परित्रातुं मलनाशाय मेऽप्यसौ अङ्गवृत्तान्तप्रकरणं लङ्कारक्षकराक्षस्या शङ्कादायि भुजाबल शङ्कादूरां शनेर्बुद्धिं शं कामपि च सम्पदम् अक्षराक्षसतातादिवक्षोभेदक सद्भुज अक्षरास्य वरं कृत्वा रक्ष मां पवनात्मज भुजसारसमानीतनिजपक्षजयप्रभो गजवक्त्रादिविश्लाघ्य भजतः कुरु मे दयाम् भुजमूले पराधृत्वा गजतुल्यगति प्रभु भजतादिति सुग्रीवं भजमानमहं भजे कार्यालये नराः केचित् वार्यादिसदृशाः स्थिताः आर्यालयानुकम्पाया वार्यास्तान् बाधनान् मम नार्यासक्तिर्न ते धीर कार्याणां साधेन क्षम आर्यासक्ता सदा धीस्ते कार्यास्मिन् करुणा त्वया पृच्छवर्णिमुपादाय स्वच्छलङ्कापुरीं दहन् कञ्चपं चादिमं वोढा यच्छतात् कुशलं मम भेषजाद्रिभुजो भाति वैशमानुषसक्तधीः कोशपूरकवीक्षोड्यो द्वेषलोभादिवारकः तरुभञ्जनदक्षेण ह्युरुविक्रमपाणिना कुरुभञ्जनमस्माकं करुणाकर पाष्पनां परपूर्दहने दक्ष वरबालकपीश्वर गरतुल्यानि पापानि हरतान् मामकान्यपि हरवीर्यसमुद्भूत परसैन्यविनाशक परस्वे परदारे च हर मे वीक्षणादिकं गदया मण्डितः पाणिः सदया बुद्धिवृत्तयः मदमानविहीनास्ते गदहारी त्वमेव मे मारुते स्खलनं ने तेनो उरुजातादिदर्शने चारुते वर्णितेत्याहु चारु मे त्वं व्रतं कुरु अविनीता इमे धूर्ता अविनीतात्र ते स्थितः भवित्येते क्षिपन् भान्ति सवित्रा गुरुमान् कपिः विनता पौत्रवीर्याणि विनता पुत्रसारथौ विनतो वर्णयन् भान्ति विनते क्षेमदः कपिः मण्डलं मम भित्वागात् चण्डवेगस्य चाण्डजः पुण्डरीकाक्ष दृष्ट्येति चण्डरश्मिवचो भजन् वीर एष रतो नित्यं नीरजायत लोचने सूरशिष्यो न तं पातु शूरवर्याभिवन्दितः धनुषाभूषिते सक्तो हनुमान् वारयेन्मम अनुयाताङ्गदो नित्यम् अनुयाताङ्गनामतिः हनुभूषणनामासौ तनुभूषणदर्शनात् ननु तद्मपति गोप्ता क्व नु तत्सदृशो भवेत् वृक्षराजवचोद्वृद्धो रक्षसां पुरमाश्रितः अक्षमुख्यपुध्वंसी रक्षणं तनुतान् मम रामस्य चरितं प्रोच्य सामवाग्भरतं कपिः ग्रामं नन्दिमुखं प्राप्य क्षेमसंयुक्तमातनोत् यथायं प्रणतानस्मान् तथा वितनुतां सदा कथामेधाह्यदिन्यस्य पता यातो सतामपि अंजनाचलवासी च कंचनाभ हरिर्हरिः अंजनागर्भसम्भूतो भञ्जको पाम्पनां मम अग्रीवान् राक्षसान् कृत्वा सुग्रीवप्रीतिकृत् कपिः सुग्रीवः पञ्चवक्त्रैर्मां सुग्रीवं तनुतां नतं गीतान् सारथिना सर्वान् श्रोतायं केनचित् कपिः सीतां श्रीरामवृत्तान्तैः पाता मां पातु सर्वदा वातस्य तनयो लोके ताततुल्यबलः कपिः जात एष सदा रक्षेत् वातरोगादिमञ्चनम् अर्चामूर्तिप्रकरणं केसरी क्षेत्रजो वक्त्रे केसरीन्द्रं पुरोददत् केसरीन्द्रौ निजास्येषु भासते नाम पर्वते नरसिंहे रतो नित्यं नरसिंहं पुरोददत् पुरं चोलहरेः कुर्वं वरं भाति वरप्रदः विश्वरूपधरो भाति विश्वमङ्गलदः कपिः विश्वरक्षककेशानां विश्ववन्दितमन्दिरे तुङ्गमूर्तिरयं भाति नङ्गनल्लूर्
पुरे हरिः अङ्गभक्त्रे हरिं पश्यन् मङ्गलानि ददन्नते द्वादशशीतनोः छात्रः द्वादशोऽनु चरैरयं ता दशाननमाह हर्ता मे दयेत पुरी स्थितः आदिव्याधिहरो देवः यो धिया भजतो मम साधितश्रीजलं दत्त्वा लोदिवीत्यालयान्दुतः आहरन् कृपपातो मे मेहरचन्द्र स्वापने स्थितः श्रीहरेः पार्श्वगो रक्षेत् श्रीहरिर्मारुतिः सदा वैकुण्ठविमोकोऽप्येष वैकुण्ठपतिसेवकः वैकुण्ठसुखदो मेत्र वैकुण्ठकलिकल्मषः इति करुणाकरकविना कलिते प्रासाति सुन्दरे शतके वैकुण्ठादिपनिनिलये सेव्यो जुषतां च सुन्दरो नाम्ना मङ्गलायतने सक्तं सुन्दरं प्रतिनिर्मितं सुन्दरं शतकं दद्यात् मङ्गलं पठतामिदं रङ्गलक्ष्मण प्रत्ययाख्याया शास्त्रसाहिती वल्लभः कविः रङ्गलक्ष्मणाचार्यनिर्मितं गव्यलेपनं तं जगौ कपिम् इति श्रीनवनीतहनुमत्शतकं समाप्तम्।